यावतः कुरु सर्वमायुरुपासता हे बुद्धियमन्त्रम् मे गोपाय यमृषयस्त्रैविदा विदुः सामानि यजोगुंषि आहि श्रीरमृता सता ॐ ब्रह्मात्मन्वद सृजता कामयता आत्मना पद्येयेति आत्मन्नात्मन्नित्यामन्त्रयता तस्मै दशमगुं होतः प्रत्यशृणु दशहोतोऽभवत् दशहोतो हवैनामैषः वा एतन्दशहोतगुं सन्तम् दशहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै सप्तमगुं होतः प्रत्यशृणोत् सप्तहोतो भवत् सप्तहोतो हवैनामैषः वा एतगुं सप्तहोतगुं सन्तम् सप्तहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै षष्ठगुं होतः प्रत्यशृणोत् षड्ढोतो भवत् षड्ढूतो हवैनामैषः वा एतगुं षड्ढोतगुं सन्तम् षड्ढोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै पञ्चमगुं होतः प्रत्यशृणोत् पञ्चहूतो भवत् पञ्चहूतो हवैनामैषः वा एतं पञ्चहूतगुं सन्तम् पञ्चहोतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः आत्मन्नात्मन्नित्यामन्त्रयता तस्मै चतुर्थगुं होतः प्रत्यशृणोत् चतुर्हूतो भवत् चतुर्हूतो हवैनामैषः वा एतम् चतुर्होतगुं सन्तम् चतुर्होतेत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवाः तमब्रवीत् वै मेले तिष्ठगुं होतः प्रत्यश्रोति त्वयैनादाख्यातार इति तस्मान्नुहैनागश्चतुर्होतार इत्याचक्षते तस्मात् शुश्रूषः पुत्राणागुं हृद्यतमः नेदिष्ठो हृद्यतमः नेदिष्ठो ब्रह्मणो भवति य एवं वेद पर्याप्या अनन्तराय रात्रोत्तममहर्भवति सर्वस्याप्यै सर्वस्य नित्यै सर्वमेव जयाप्नोति गोविन्द गो जय श्रीराम।